सप्तमोऽध्यायः। गोकर्णक्षेत्रमाहात्म्यम्। श्रीगणेशाय नमः। श्रीदत्तात्रेयाय नमः। नामधारक ऊचेतम् कृपया विस्तरेण मे। गोकर्णमहिमानं तम् वद केलेभिरेवरम्। हित्वा समस्ततीर्थानि श्रीपादो यत्र संस्थितः। कथां कथय मे तस्य क्षेत्रस्य त्वं पुरातनीम्। यस्यास्ति सद्गुरौ प्रीतिः सतीर्थमहिमश्रुतिम्। वाञ्छतीतः कृपामूर्ते ज्ञानज्योतिर्वदस्व मे। सिद्धः प्राहैकचित्तः सन् शृणु त्वं नामधारक। गोकर्णमहिमानं ते कथयिष्यामि विस्तरात्। पूर्वमिक्ष्वाकुवंशे भूद्राजा मित्रसहाभिदः। सर्वधर्मरतः शूरः क्षत्रियाणां प्रतापवान्। राजा सकलधर्मज्ञो विवेकी श्रुतितत्परः। कुलाभिमानी बलाढ्यो नित्योद्योगोदयानिधिः। एवं सन्नेकदा राजा मृगयार्थं वनं गतः। प्रविष्टो भून्महारण्यं सिंहादेर्यत्र संस्थितिः। राजा निर्मनुजेरण्ये विनेश्यन् व्याघ्रपूर्वकान्। ददर्शज्वलनाकारं दैत्यमेकं भयानकम्। सज्जीकृतधनुराजा ववर्षामर्षणशरान्। तैर्बाणैरसुरो विद्धो मूर्छितो निपपातकौ। भ्राता तस्य बली दृष्ट्वा म्रियमाणं स्वसोदरं। विलीय विललापाति दुःखितो भ्रातृशोकतः। त्यजन् प्राणान् स दैतेयः प्राहासि त्वं सहोदरः। तर्हि मद्धिंसकं भूपं घातयैनं प्रयत्नतः। इति सोदरमाभाष्य स दैत्यः पञ्चतामितः। तद्भ्राता सोऽपि मायावी नररूपधरोऽभवत्। नृरूपेण नृपं प्राप्य बलिनस्तस्य भूपतेः। सौम्यवाक्सेवको भूत्वा तं भेजेतीव नम्रवत्। विज्ञाय कपटी नित्यं स्वामिनोऽस्य मनोगतम्। आनुकूल्येन तं भेजे राजानं वनचारिणम्। दुष्टजीवान् नृपो हत्वा हिंस्रान् सन्तुष्टमानसः। परावृत्य पुनः प्राप्तः स्वपुरीं सेवकान्वितः। छिद्रं पश्यन् स दैत्योऽपि कापट्येन स्थितस्ततः। राज्ञा प्राप्ते पितृश्राद्धे वसिष्ठाद्यानि मन्त्रिताः। तस्मिन् दिने स्वयं पाकस्थाने कपटिसेवकम्। तत्कापट्यानभिज्ञस्तं नियोज्य प्राह भूपतिः। सेवकात्र त्वया स्थित्वा यद्यदाज्ञापयत्यसौ। वल्लभस्तत्तदानीय
पाकसिद्ध्यै प्रदीयताम् तथेति स प्रतिश्रुत्य नरमांसं प्रयत्नतः कापट्येन ददौ तस्य पाकोऽप्यज्ञानतः कृतः परिवेषणकाले तु ज्ञानदृष्टिर्ऋषीश्वरः ज्ञात्वा चुकोपभूपाय वसिष्ठः प्राब्रवीच्छपन् राजन्नो मानुषं मांसमस्पृश्यमुपकल्पितं धृतमेतेन पापेन भवत्वं ब्रह्मराक्षसः इति शापवचः श्रुत्वा क्रुद्धो राजा महाबलः शापं दातुं स्वयं तस्मै प्राह शापः कुतोऽर्पितः न ज्ञातो मांसपाको मे नायं पाको मदाज्ञया जातः शापो वृथा दत्तस्तुभ्यं दास्याम्यहं तथा इत्युक्तोदकमादाय स्वाञ्जलौ शपतीश्वरे मदयन्ती सती प्राप्य वारयामास तं पतिं राज्ञी प्राह महादोषो गुरुशापाद्भविष्यति तद्वाक्यं न वृथा तस्तत्पदे भजतरिष्यसि इति भूपतिराश्रुत्य मदयन्ती सती वचः स्वाञ्जलिस्थोदकं दुष्टं जहौ तत्पतितं पदे कल्माशसलिलस्पर्शाद्दैवयोगेन पादयोः कल्माशपादनामाभूद्भूपतिर्ब्रह्मराक्षसः राजपत्नी वसिष्ठस्य गृहीत्वा चरणौ दृढं प्राहेयतालं कोपेन स्वामिन् बालं समुद्धर ततः शान्तो वसिष्ठोऽभूत् करुणं प्राह सर्ववित् उषित्वा 12 समा भविष्यत्येव पूर्ववत् मैत्रावरुणिरित्युक्त्वा वसिष्ठस्वाश्रमं गतः ब्रह्मराक्षसतां प्राप्य वनं मित्रसहो ययौ निर्मनुष्ये वने स्थित्वा स राजा ब्रह्मराक्षसः अभक्षयन् नृपश्वादीन् निजकर्मविपाकतः एवं सन्नेकदा दैवान् मार्गगौ विप्रदम्पती दृष्ट्वा भक्षयितुं प्राप राक्षसः स भयानकः व्याघ्रः पशुमिवागत्य द्विजमत्तुं समाददे ब्राह्मणी सहसा दृष्ट्वा भीतभीतान्वधावत् शोकेन महाता व्याप्ता ब्राह्मणी तमभाषत स्वामिन्मे रक्ष सौभाग्यं मुञ्च प्राणेश्वरं पितः माहिंसीर्मे पतिं प्रीतिर्ममातीवात्र वल्लभे त्यज वारय मे शोकं भक्ष मां वा यथा सुखं पतिं विना तु नारीणां वृथा जननमश्मवत् मां भक्ष प्रथमं दीनां पत्युः प्राणांश्च रक्ष वा रूपलावण्यसम्पन्नो युवायं वेदशास्त्रवित् प्राणरक्षणतोऽस्य त्वं जगद्रक्षणपुण्यभाक् कृपां कुरु भविष्यामि दुहिता तव मानद यदि पुत्रा भविष्यन्ति वर्धयिष्यामि ते भिधाम् एवं बहुप्रकारेण
सशोकव्याप्तया तया बोधितोऽपि न तद्वाक्यं मत्वा भक्षितवान् द्विजम् भक्षितं स्वपतिं दृष्ट्वा शापं तस्मै प्रदास्यति ब्राह्मणी राक्षसं प्राह शृणु मे पापशापगाम् त्वं राजा सूर्यवंशीयः शापाद्राक्षसतामितः पुनर्द्वादशवर्षोर्ध्वं दैवाद्राजा भविष्यसि करिष्यसि महिष्यात्वं रतिं चेन्मृतिमेष्यसि अनाथविप्रहिंसोत्थं दुरात्मन् भोक्ष्यसे फलम् एवं क्रुद्धा सती तस्मै शापं दत्त्वा प्रयत्नतः पत्युरस्थीन्युपादाय विधिनाग्निं विवेशस एवं द्रुपो द्वादशाब्दानुषित्वा गहने वने शापकाले व्यतिक्रान्ते राजा भूत्वा पुरं ययौ स्मरातुरास्य महिषी पूर्ववृत्तं समागतम् आलिङ्गितुमुपागात्तां ब्राह्मणी शापमब्रवीत् श्रुत्वा पतिवचो दीना मदयन्ती सुदुःखिता त्यक्तुं प्राणान् प्रवृत्ता भून्मनसातीव दूयत राजापि दुःखितो भूत्तं मदयन्ती वचोब्रवीत् 12 मे कष्टं नष्टं नाप्तापि सन्ततिः इति तस्या वच श्रुत्वा नेत्राभ्यां जलमुत्सृजन् शोकाविष्टो वदद्राजा किं करोमि विधिर्बली ततः पुरोहितान् वृद्धान् मन्त्रिणोति विशारदान् आहूय ब्रह्महत्यादि सर्वं तेभ्यो न्यवेदयत् पुरोहिता मन्त्रिणश्च प्राहुः पापविमोचनम् तीर्थाचारं कुरु ततः त्वं पुनीतो भविष्यसि इति श्रुत्वा वचस्तेषां राजा तीर्थपरोऽभवत् सकलानि च तीर्थानि सिषेवे स यथाविधि प्रतितीर्थं नृपो गत्वा स्नानं कृत्वा विधानतः वस्त्रान्नदानदानाद्यैर्यज्ञैर्विप्रान् सुरानपि तर्पयामास सद्भक्त्या ब्रह्महत्या तथापितं सुघोररूपानुगता न मुमोच कथञ्चन स राजा बहुकष्टेन निर्विण्णो मनसा भृशम् चिन्ताग्रस्तो ययौ दैवात् सुन्दरीं मिथिलापुरीं पुरबाह्यप्रदेशे स चिन्ताविष्टो भृशं नृपः वृक्षच्छायां समासाद्य निशसादस्त्रियान्वितः ऋषीश्वरैर्युतो यद्वद्गणैरुद्रः प्रकाशितः गौतमाख्यो ऋषिवरः सहसा समुपागतः दृष्ट्वा तं गौतमं राजा पतितस्तस्य पादयोः नमस्कृत्यातिभक्त्या तं हर्षेण महताप्लुतः दुःखितं तं समाश्वास्य गौतमः करुणार्द्रधीः आदितः सर्ववृत्तान्तं पप्रच्छक्षेम च राष्ट्रं ते केन वाक्रान्तं वनवासः कुतस्त्वयं
चिन्ताव्याकुलितो भासि किमर्थं वद सुव्रत। इति तस्य वचः श्रुत्वा स राजा प्राह दुःखितः। दैवाल्लग्नो ब्रह्मशापो ब्रह्महत्यापि चागता। प्रायश्चित्तादिकं चीर्णं यज्ञाद्या अप्यनुष्ठिताः। समस्तक्षेत्रतीर्थादौ धर्माद्याचरितं मया। अद्यापि दोषशान्तिर्मे न जाता व्रतचारिणः। ब्रह्महत्या घोरवेशाथापि मामनुवर्तते। अद्य मे सफलं जन्म दृष्टं ते पावनं पदम्। नश्येदतः परं कष्टम् इत्युक्त्वा तत्पदे ग्रहीत्। श्रुत्वा भूपस्य वचनं गौतमः करुणाकरः। प्राहमाभिशङ्करस्ते त्राता मृत्युञ्जयो भयः। तव पापविनाशार्थं तीर्थं ते कथयाम्यथ। महापापापहं क्षेत्रं गोकर्णाख्यं सुपावनम्। गोकर्णस्मरणात् सद्यो ब्रह्महत्यादिनश्यति। ईश्वरो यत्र वसति सदा मृत्युञ्जयः शिवः। यथा कैलासशिखरं यद्वा मन्दरकन्दरं तद्वद्गोकर्णं कर्पूरगौरेश वसति स्थलम्। यथा निश्युद्गते ध्वान्ते वह्निना शशिनापि वा सर्वथा पैति नविना सहस्रकिरणोदयात्। तथैवेतरतीर्थाद्यैर्नाहंसः सर्वथा क्षयः। गोकर्णदर्शनादेव सर्वं नश्यति पातकम्। ब्रह्महत्या सहस्राणि सद्यो गोकर्णदर्शनात्। नश्यन्ति स्मरणादस्य पूतात्मा जायते नरः। इन्द्रोपेन्द्रविरिञ्च्याद्याः सिद्धार्था यत्र देवताः। यत्र तप्त्वा तपोनेके जाता लब्धमनोरथाः। तद्गत्वा भक्तिपूर्वं ये ज्ञानिनस्तप आदिकम् कुर्वन्ति तल्लक्षगुणं भवेत् क्षेत्रप्रभावतः। यत्र सिद्धिं गता ब्रह्म विष्णुशक्रादयो मराः। निवासमात्रतः शीघ्रं किं वक्तव्यमतः परम्। कैलासं विद्धि गोकर्णं साक्षादीशं महाबलम्। विघ्नेश्वरेण श्रीविष्णोराज्ञयैव प्रतिष्ठितम्। पुण्ये गोकर्णके क्षेत्रे निवसन्त्यखिलासुराः। ब्रह्मा विष्णुश्च मघवा विश्वे देवा मरुद्गणाः। सूर्यश्चन्द्रोष्टवसवः पूर्वद्वारं समाश्रिताः। महाबलेश्वरं नित्यं भक्तियुक्ता उपासते। यमोऽग्निश्चित्रगुप्तश्च रुद्राः पितृगणास्तथा। उपासते सदा भक्त्या दक्षिणद्वारमाश्रिताः। देवा वरुणमुख्याश्च पश्चिमद्वारमाश्रिताः। उपासते प्रीतियुता गोकर्णे चन्द्रमौलिनम्। कुबेरो भद्रकाली च
समीरः सप्तमातृकाः महाबलेशमर्चन्ति द्वारमुत्तरमाश्रिताः विश्वावसुश्चित्ररथश्चित्रसेनादयः सदा गन्धर्वास्तत्र गीतेन शङ्करं पर्युपासते कश्यपोत्रिर्वसिष्ठश्च कण्वाद्यामुनयो मलाः तपसाराधयन्तीशं क्षेत्रं गोकर्णमाश्रिताः तिलोत्तमोर्वशीरम्भाघृता चीमेन कामुखाः महाबलेशाभिमुखं नित्यं नृत्यन्ति भक्तितः महर्षयः कृतयुगे विश्वामित्रपुरोगमाः जाबालिजैमिनि भरद्वाजाद्याः सिद्धिमाप्नुयुः सनकाद्याः कुमाराश्च नारदाद्याः सुरर्षयः मरीच्याद्या मानसाश्च भजन्त्युपनिषद्विदः सिद्धाः साध्या मुनीशाश्च दण्डिनो ब्रह्मचारिणः निर्गुणाश्चाजिनधरास्तत्र शम्भुमुपासते त्वगस्थिमात्रा वशिष्ठदेहा अपि महाधियः अनुतिष्ठन्ति चार्चन्ति भक्त्या तं चन्द्रमौलिनं गन्धर्वाः पितरः सिद्धा वसवोष्टा उपासते विद्याधराः किन्नराश्च त एत्यैत्य पुनः पुनः सगुह्यकाः किं पुरुषाः शेषनागाहितक्षकाः भूताः पिशाचा बेताला आयन्तीक्षितुमीश्वरम् भूषिता भूषणैर्दिव्यैर्देवा देवी समन्विताः सूर्यकान्तिविमानस्थाः स्वरायन्तीशमीक्षितुम् केचित् स्तुवन्ति गायन्ति केचिन्नृत्यन्ति भक्तितः पूजयन्ति नमन्तीशं केचिद्दर्शनलालसाः येषां केषां तु भूपाल याया मनसि वासनाः तास्ताः सिद्ध्यन्ति तत्रैव नेदृशा सदृशं क्वचित् महर्षयोगस्त्यमुखाः कन्दर्पाग्न्यादयो मराः प्रियव्रताद्या राजानः क्षेत्रेऽस्मिन् लेभिरे वरान् शिशुमारो भद्रकाली त्रिकालं लिङ्गमर्चति तार्क्ष्याद्या अत्र सर्पादीन्न हिंसन्त्यहिता अपि रावणः कुम्भकर्णश्च तथान्ये राक्षसा इह जातलब्धवरा नित्यमर्चतीशं विभीषणः एवं सर्वं देवकुलं सिद्धदानवमण्डलम् ईशमाराध्य गोकर्णे कृतकृत्यमभूदिह स्वनाम्ना केचनात्रैव लिङ्गानि स्थापयन्ति प्राप्नुवन्ति वरानत्र पुरुषार्थांश्चतुर्विधान् ब्रह्मा विष्णुः कार्तिकेयो लिङ्गान्यत्र स्वनामतः गोकर्णे स्थापयामासुर्विनायकमुखा अपि धर्मः क्षेत्रपतिर्दुर्गा देवी शक्तिस्तथैव च स्वनामान्वितलिङ्गानि स्थापयामासुरादरात् असङ्ख्यातानि लिङ्गानि सन्ति यत्र पदे पदे असङ्ख्यातानि तीर्थानि
ಕ್ಷೇತ್ರೇ ಗೋಕರ್ಣಸಂಜ್ಞಿತೆ ಗೋಕರ್ಣಮುತ್ತಮಂ ಕ್ಷೇತ್ರಂ ತೀರ್ಥಾನ್ಯತ್ರೋದಕಾನಿ ತು ಲಿಂಗಾನಿ ಸರ್ವೇ ಪಾಷಾಣ ಯತ್ರ ಸಂತಿ ಪದೇ ಪದೇ ಕೃತೆ ಶ್ವೇತಂ ಲೋಹಿತಂಚ ತ್ರೇತಾಯಾಂ ಲಿಂಗಮೀಶಿತುಃ ದ್ವಾಪರೆ ಪೀತವರ್ಣಂ ಚ ಕೃಷ್ಣವರ್ಣಂ ಕಲೌ ಯುಗೆ ಸಪ್ತಪಾತಾಲತಲತಸ್ಥಿತಂ ಲಿಂಗಂ ಮಹೋನ್ನತಂ ಕಲೌ ಭೂತ್ವಾ ಮೃದುತರಂ ಸೂಕ್ಷ್ಮರೂಪೇಣ ದೃಶ್ಯತೆ ಪಶ್ಚಿಮಾಬ್ಧಿತಟೇ ರಮ್ಯಂ ಕ್ಷೇತ್ರಂ ಗೋಕರ್ಣಸಂಜ್ಞಿತಂ ಪರಮಾಶ್ಚರ್ಯದಂ ಬ್ರಹ್ಮಹತ್ಯಾದಿಕಲುಷಾಪಹಂ ಮಹಾಂತಿ ಪಂಚ ಪಾಪಾನಿ ಬ್ರಹ್ಮಹತ್ಯಾಮುಖಾನಿ ತು ಪರದಾರಗಮಾದೀನಿ ದುರಾಚಾರಭವಾನಿ ಚ ತತ್ರ ದರ್ಶನಮಾತ್ರೇಣ ನಶ್ಯಂತಿ ಸಕಲಾನಿ ಗೋಕರ್ಣಲಿಂಗದೃಷ್ಟ್ಯೈವ ಕಾಮಾನ್ ಲಬ್ಧ್ವಾಮೃತಂ ವ್ರಜೇತ್ ತತ್ರ ಸ್ಥಿತ್ವಾ ಪುಣ್ಯದಿನೇ ಯೇ ಭಕ್ತ್ಯಾರ್ಚಂತಿ ಭೂಭುಜ ಯಾಸ್ಯಂತಿ ರುದ್ರಲೋಕಂ ತೇ ನಾತ್ರ ಕಾರ್ಯಾ ವಿಚಾರಣ ಯದಾ ಕದಾ ವಾ ಗೋಕರ್ಣಂ ದೈವಾದಾಗತ್ಯ ಯೋ ನರಃ ಭಕ್ತ್ಯಾರ್ಚತಿ ಮಹೇಶಂ ಸ ಬ್ರಹ್ಮಲೋಕಮವಾಪ್ನುಯಾತ್ ರವೀಂದು ಸೌಮ್ಯವಾರೇಷು ಪೌರ್ಣಿಮಾಮಾದಿಪರ್ವಸು ಸ್ನಾತ್ವಾ ಸಮುದ್ರಸಲಿಲೆ ಯೋದಾನಾದಿಕರೋತಿ ಚ ಶಿವಪೂಜಾಂ ವ್ರತಂ ಹೋಮಂ ಜಪಂ ಬ್ರಾಹ್ಮಣತರ್ಪಣಂ ಕಿಂಚಿತ್ ಕೃತಮಿಹ ಕ್ಷೇತ್ರೇ ತದನಂತಫಲಂ ಭವೇತ್ ವ್ಯತಿಪಾತಾದಿಕಾಲೇಷು ಸೂರ್ಯಸಂಕ್ರಾಂತ್ಯಹಸ್ಸು ಚ ಪ್ರದೋಷೇ ಶಿವರಾತ್ರ್ಯಾಂ ತತ್ಪೂಜಾ ಪುಣ್ಯಮನುತ್ತಮಂ ಕಿಂ ಬ್ರುವೇ ಕ್ಷೇತ್ರಮಾಹಾತ್ಮ್ಯಂ ಬಹವೋ ಲೇಭಿರೇ ವರಾನ್ ಭಕ್ತವತ್ಸಲ ಈಶೋऽಸೌ ಪುಷ್ಪಮಾತ್ರೇಣ ತುಷ್ಯತಿ ಮಾಘಮಾಸೇಸಿತೆ ಪಕ್ಷೇ ಶಿವರಾತ್ರ್ಯಾಂ ನಿಶೀಥಕೆ ಬಿಲ್ವಪತ್ರಾರ್ಪಣಾದತ್ರ ಫಲಂ ತ್ರೈಲೋಕ್ಯದುರ್ಲಭಂ ಏವಂ ನಿರುಪಮಂ ಕ್ಷೇತ್ರಂ ಯೇನ ಯಾಸ್ಯಂತಿ ದುರ್ಭಗಾಃ ನ ಶೃಣ್ವಂತ್ಯಪಿ ಯೇ ಮೂಢಾ ಬಧಿರಾಸ್ತೇನ ಸಂಶಯಃ ಉಪೋಷಣಂ ಜಾಗರಣಂ ಯೇ ಕುರ್ವಂತೀಶ ಸನ್ನಿಧೌ ತಾನಿ ತೇಷಾಂ ಸ್ವರ್ಗಮಾರ್ಗಸೋಪಾನಾನಿ ನ ಸಂಶಯಃ ಗೋಕರ್ಣಸ್ಥಾನಮಹಿಮಾ ಚತುರ್ವಿಧಪುಮರ್ಥದಃ ಲೋಕಾ ಅನೇಕೆ ಗೋಕರ್ಣೇ ಸಂಪ್ರಾಪ್ತಾ ದುರ್ಲಭಾನ್ ವರಾನ್ ಸ್ನಾತ್ವಾ ತೀರ್ಥೇಷು ಮುಖ್ಯೇಷು ಭಕ್ತ್ಯಾ ಸಂಪೂಜ್ಯ ಮುಕ್ತಿದಂ ಮಹಾಬಲೇಶ್ವರಂ ಲಿಂಗಂ ಪಾಪಮುಕ್ತೋ ಭವೇನ್ನರಃ ಏವಂ ಗೋಕರ್ಣಮಾಹಾತ್ಮ್ಯಂ ಶ್ರುತ್ವಾ ಗೌತಮವಕ್ತ್ರತಃ ಪ್ರೇಮ್ಣಾ ಮಿತ್ರಸಹೋ ರಾಜ ಹೃಷ್ಟಃ ಪಪ್ರಚ್ಛತಂ ಮುನಿಂ ಮುನೇ ಗೋಕರ್ಣಮಾಹಾತ್ಮ್ಯಂ ವರ್ಣಿತಂ ವಿಸ್ತರೇಣ ಮೇ ನಿದರ್ಶನಂ ವದಸ್ವ್ಯೈಕಂ ಮುಕ್ತಃ ಕೋತ್ರ ಮಹಾಂಹಸಃ ತನ್ಮ್ಯಹಂ ಗೌತಮಸ್ವಾಮಿನ್ ಕೃಪಯಾ ಪರಯಾ ವದ ಇತ್ಯುಕ್ತ್ವಾ ಭೂಪತಿಸ್ತಸ್ಯ ಗೌತಮಸ್ಯ ಪದೇ ಗ್ರಹೀತ್
गौतमः प्राह गोकर्ण महिमानं महीपते यत्र मुक्ता महापापा मया दृष्टा सहस्रशः शृण्वेकदागमं क्षेत्रं गोकर्णं शिवरात्र्यहे माघे मास्यसि ते पक्षे सम्प्राप्ता यात्रिका जनाः मध्याह्न उपविष्टोऽहं वृक्षच्छायामुपाश्रितः दूरादद्राक्षमायान्तीं चण्डालीं रोगपीडितां वृद्धामन्धां शुष्कमुखीं क्षुधितां व्रणपीडितां पूयशोणितदुर्गन्धां दुर्दशां कृमिपीडितां गण्डमालोदरव्याप्तां दन्तहीनां सुविह्वलां कफावरुद्धकण्ठीं तां म्रियमाणां दिगम्बराम् आदित्यकिरणस्पर्शादपि भाति मरिष्यति सर्वाङ्गशूलदुःखार्ता मया दृष्टा गलद्गुदा विधवा केशरहिता प्रस्खलन्ती पदे पदे सद्यः प्राणां त्यजन्तीव वृक्षच्छायामुपागता आगत्य वृक्षच्छायां सा पपातधरणीतले प्राणांस्तत्याज तत्रैव पश्यतो मम सन्निधौ अकस्मात् तत्र कैलासाद्विमानं सूर्यसन्निभम् अवतीर्णं तत्र दूताः शूलखट्वाङ्गधारिणः चन्द्रार्धमौलिनः सर्वे शैवास्ते चन्द्रकान्तयः किरीटकुण्डलधराश्चत्वारो दिव्यरूपिणः ईदृग्विमानं सूर्याभं विचित्रं सुविराजितं चण्डालीं नेतुमायातं दृष्ट्वाहं विस्मितोऽभवम् शिवदूता मया पृष्टाः किमर्थं ह्यागता इति आगता स्मो वयं नेतुं चण्डालीमिति ते ब्रुवन् इति श्रुत्वा वचस्तेषां विस्मयो मे महानभूत् तान् पृच्छं पुनर्भूप सावधानमनाशृणु किमीदृशीयं चण्डाली विमानं दिव्यमर्हति कस्थापयेच्छुनीं नीत्वा दिव्यसिंहासनोपरि एतया जन्मतो दूताः पापौघः सञ्चितो महान् कथमर्हति लोकं सा कैलासं पापरूपिणी पशुमांसाहारवृद्धा जीवहिंसापरायणा कुष्ठिनी पापिनी त्वेषा कथं कैलासमर्हति यस्या न हि शिवज्ञानं तपःसाधनमेव वा दया सत्यविहीनेयं कथं कैलासमर्हति नैतया शिवपूजापि कृता पञ्चाक्षरी जपः न शिवस्मरणं वासा कथं कैलासमर्हति शिवरात्रोपवासादि नैतयापि कदा कृतं न दत्तं दानमप्येषा कथं कैलासमर्हति न ज्ञातमेतया तीर्थं स्नानं पर्वणि नो कृतं नाचीर्णं व्रतमेप्येषा कथं कैलासमर्हति सर्वाङ्गे बहुदुर्गन्धः
पूयमस्रं गलत्यपि चण्डालीयं सुदुर्वृत्ता कथं कैलासमर्हति अस्तु पूर्वार्जितं पापं पतन्ति मुखतोऽद्यतु कीटास्येयं गलत्कुष्ठा कथं कैलासमर्हति पापिनीयं दुराचारा कथं नेया शिवालयं चराचरेति निन्द्यां तां कुहनेतुं समागताः पापिनीं सुदुराचाराम् अनर्हां शिवमन्दिरं किमर्थं नेतुमायाताः कौतुकं प्रतिभाति मे इति पृष्टा मया ते तु हृष्टा मामब्रुवंस्तदा चण्डाल्याः पूर्वजन्मादि तत्ते वक्ष्यामि भूमिप दूता ऊचुरियं पूर्वजन्मनि ब्रह्मवंशजा सौमिनी नाम विख्याता सोमबिम्बमुखीवरा दृष्ट्वा तां सुन्दरीं बालामनुरूपं वरं पिता अन्वेष्य क्वापल्यब्ध्वा भूच्चिन्तावेष्टितमानसः विवाहस्यति कालं समत्वा साधारणं द्विजं दृष्ट्वा तस्मै स गृह्योक्त विधिना तां सुतां ददौ उद्वाहिता नवोढासा पत्युर्भवनमन्मगात् कञ्चित्कालं निजगृहे स्थिता सा रुचिराकृतिः ततः कालेन कियता तद्भर्ता पञ्चतामितः दैवयोगेन विधवा बाल्य एवाभवत्तु सा ततो मातापितृभ्यां सा समानीताधवालयात् पत्या विरहिता खिन्ना सञ्जाता साति दुःखिता सुन्दरी प्राग्वयस्का सा स्मरव्याप्ता प्रतिक्षणं तरुणं पुरुषं दृष्ट्वा मनो जेतुं शशाकनो स्मरातुरा रहसि सा जारकर्मरताभवत् तदपि प्रकटं जातं पातकं न हि गोप्यते सा नारी विधवा पूर्ववयस्काप्यतिसुन्दरी विषया क्षिप्तमनसा चञ्चलाभूत् सदैव हि तादृशी सुदाराचारा ज्ञातिभिर्व्यभिचारिणी मातापितृसुहृद्भिश्च सममेव बहिष्कृता ततः पित्रादयः सर्वे तां त्यक्त्वा दूषितां सुतां प्रायश्चित्तेन ते शुद्धास्तत्सांसर्गिकदोषतः पूर्वं सा शङ्किता चापि ततो निःशङ्कतां गता स्पष्टं तत्रैव नगरे रेमे सा कामदूषिता तत्रैकं सुन्दरं वेश्यमनुरूपं विलोक्य सा तरुणं रमणं तेन रेमे तद्रूपमोहिता गेहिनी तस्य वैश्यस्य भूत्वा दुष्कृतकारिणी रमणी रममाणा सस्वकुलत्रयवैरिणी स्त्रियः कामेन नश्यन्ति ब्राह्मणो हीनसेवया राजानो ब्रह्मदण्डेन यतयो भोगसङ्ग्रहात् साहोरात्रं तेन साकं नष्टबुद्धिररीरमत् तस्यास्तु रममाणायाः
पुत्रा अपि बभूविरे मांसाहाररता नित्यमुन्मत्ता मद्यपानतः भूत्वा वैश्यस्य महिषी सर्वमेवं वयोनयत् कदाचन मदान्धा सा योषामेशभ्रमेण तु आहारार्थं धेनुवत्सं निजघानदुरात्मिका निधाय शिक्ये वत्सस्य वराङ्गमपरेहनि अत्तुं नष्टमतिः सद्यः शेषं पक्त्वा च खादसा भ्रान्ता सा मद्यपानेन गाढं सुप्त्वा परेहनि प्रबुद्धा पात्रमादाय धेनुं दोग्धुं समुद्यता वत्सस्थाने तदा दृष्ट्वा मेषं भ्रान्ता गृहं गता शिक्ये वत्सशिरो दृष्ट्वा भीतात्मानमगर्हयत् सानुतप्ता शिव शिव चन्द्रमौले दुरात्मना किमिदं विहितं पापम् अज्ञानेनेति चाब्रवीत् कुप्येतपतिरेतेन दोषेणेति कुधीस्तदा अस्थिचर्मादिनिक्षिप्य सर्वं गर्ते शिरोऽपि च समीपस्थं गृहं गत्वा मृषा दुःखेन सारुदत् व्याघ्रेणापहृतो वत्स इत्येवं भर्तुरग्रतः एवमादीनि पापानि कृत्वा वैश्यगृहे कुधीः ममारसा ततो याम्या दूतास्तां नेतुमागताः नीत्वा सा पितृभिः साकं प्रक्षिप्ता रौरवादिषु दुस्तरां यातनां भुक्त्वा चण्डाली साधुनाभवत् चण्डाली गोवधादन्धा जाता सम्यगनीक्षणात् औपपत्याद्गलत्कुष्ठा पितृभ्यां परिपालिता उच्छिष्टान्नादिदानेन बाल्ये सा परिरक्षिता स्नेहेन तन्मुखे दत्त्वा ग्रासान्मात्रा यथा रुचि वृद्धा यथा यथा सापि तथा वृद्धा व्रणा अपि प्रमीतौ पितरौ बाल्ये दीनाभूत्सा निराश्रया गलत्कुष्ठेन दुर्गन्धां भ्रातरस्तां जहुस्तदा रक्षति स्मोदरं सा तु याञ्चया प्रतिवासरं तथापि नैव शान्ताभूद्बुभुक्षास्याश्च भिक्षया क्षुत्रुट्प्रपीडिता नित्यं कुष्ठेनातीव दुःखिता पूर्वकर्मविपाकेन वृद्धा सा व्रणदुःखिता दरिद्रा वस्त्ररहिता पानाशनविवर्जिता मार्गे प्रसिद्धे पतिता ययाचे सा महाजनान् पापयोगेन साथापि न लेभेन्दं क्षुधार्दिता व्याधिग्रस्ता गलत्कुष्ठा क्षीणदेहा क्षुधार्दिता पूयशोणितदुर्गन्धा कर्मणा स्वेन गर्हिता एवं सा वर्तमानाथ माघमास उपागते स्त्रीपुत्रसहिता लोका गोकर्णं गन्तुमुद्यताः शिवरात्र्यां शिवं द्रष्टुं नानादेशसमागताः हर्षेण महताविष्टा
यात्रिकागमनोत्सुकाः हस्त्यश्वरथपादातिसहिताः समलङ्कृताः राजानः समनुप्राप्ता द्रष्टुं लिङ्गं महाबलं ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा अन्याश्च जातयः महाबलेश्वरं द्रष्टुं जग्मुः सर्वेति हर्षिताः हसन्तः केऽपि गायन्तो धावन्तः केचनापरे नृत्यन्तो जग्मुरखिलाः स्मरन्तोऽजं पुनः पुनः एवं तान् गच्छतो ज्ञात्वा गोकर्णं हर्षनिर्भराः गच्छद्भिर्भिक्षुकैः साकं चण्डाली सापि निर्ययौ शिवेत्युच्चारणोत्पन्नपुण्येन क्षेत्रमागता चण्डाली सापि गोकर्णं गत्वान्नं समयाचत मार्गेण गच्छतो लोकान् क्रन्दन्ती सा बभुक्षिता करौ प्रसार्यतानन्नमयाचत महाजनान् पूर्वजन्मनि मे पापं कृतं तेनैव पीडिता क्षुधा निवारणार्थं मे ददात्वन्नं महाजनः सर्वाङ्गेषु गलत्कुष्ठां विवस्त्रां शीतपीडिताम् दृष्ट्वा मां क्षुधितामन्धां धर्मं कुर्वन्तु सज्जनाः चिरोपवासात् क्षुधया सन्दीप्तो जठरानलः मम पीडां विलोक्यैवं धर्मं कुर्वन्तु सज्जनाः न कृतं मे पूर्वजन्मसहस्रेषु मनागपि पुण्यं ततोऽतिक्लिष्टायै धर्मं कुर्वन्तु सज्जनाः एवं मार्गे पतित्वा सा चण्डाल्यन्नमयाचत शिवरात्रिव्रताहेन्नं तस्यै केनापि नार्पितं क्रन्दन्ती व्रजतो देवं द्रष्टुमन्नमयाचत कश्चित् प्राहोपवासोऽद्य नान्नमस्तीति वैहसन् बिल्वपत्रं स्वहस्तस्थं ददौ तद्धस्तयोस्तदा सावघ्रायाप्यभक्ष्यं तन्मत्वा भूमौ क्रुधा त्यजत् बिल्वपत्रं तथा त्यक्तं शिवलिङ्गे पतत्तु तत् निशीथे दैवयोगेन जातं तच्छिवपूजनम् अन्नं केनापि नो दत्तम् उपवासस्ततोऽभवत् उपोषणाज्जागरणमेवं साङ्गमभूत्व्रतम् इत्थं यत्नं विना पुण्यं तस्या जातं ततः शिवः सन्तुष्ट ईश्वरस्तेन तारकोऽभूद्भवार्णवात् एवं चण्डालिकायास्तु लब्धं व्रतफलं महत् ततोऽद्य दिवसेऽत्रैव भिक्षामाहर्तुमुद्गता उपोषणेन रोगेण श्रान्ता मार्गमजानति गन्तुमेकपदं वापि न शक्ता मन्दगामिनी आदित्यकरसंस्पर्शाद्रुग्णेयं भृशदुःखिता इयमेतादृशी जाता पूर्वकर्मविपाकतः सा चण्डालीयमत्रैव वृक्षच्छायामुपागता प्राणान् जहौ ततः शम्भुप्रेरिता स्म इहागताः शिवरात्र्युपवासाहे
शिवे बिल्वार्पणेन च जागरेण सुपुण्येन पापमस्यालयं गतम् शतजन्मार्जितं पापमेतेनास्यालयं गतम् प्रीतिपात्रं शिवस्येयमत ईशो न ऐरयत् इत्युक्त्वा शिवदूता मां तस्या उपरि ते मृतं क्षिप्त्वा ततो दिव्यदेहां तामादाय धृतं ययुः एतद्दृष्टं मया राजन् चण्डाल्यज्ञानतोऽपि सा मुक्त्वा गोकर्णमाहात्म्यम् ईदृशं लोकपावनं निःसंशयं व्रजततो राजन् गमनमात्रतः शुद्धो भूत्वेह लब्ध्वेष्टं परत्र गतिमेष्यसि इति गौतमतः श्रुत्वा तुष्टो राजापि सत्वरं गत्वा गोकर्णकं क्षेत्रं पापान्मुक्तो बभूवः तस्मात् सुपावनं पुण्यं गोकर्णक्षेत्रमुत्तमम् अत एव स्थितस्तत्र श्रीपादो नामधारक गङ्गाधरद्विजसुतोऽत्र सरस्वतीति प्रख्यात एतदवदश्रवणोत्सुकेभ्यः अज्ञानतोऽपि वसतामसतामपीदम् लब्धं फलं किमु सतां विदुषां तु वाच्यम् स्वस्ति श्रीसिद्धनामधारकसंवादरूपेण सरस्वत्याख्यगङ्गाधरात्मजविरचित नरसिंहसरस्वत्युपाख्यानसंज्ञित महाराष्ट्रभाषान्वित गुरुचरित्रसमानार्थायां वासुदेवानन्दसरस्वतीयतिविरचितायां श्रीगुरुसंहितायां ज्ञानकाण्डे सप्तमः